पूर्वादिदिक्षु दशहोत्रादिमन्त्रान् पठित्वा अग्निर्गर्भिः सेनेन्द्रस्य इत्यादिभिः मन्त्रैः तं सुगन्धद्रव्यं स्थागरपिष्टं तथा सुगन्धद्रव्यविशेषः तं पिष्टं मन्त्रयित्वा तस्याः मुखे वा स्वस्य मुखे वा परस्य मुखे वा अलङ्कारं कृत्वा तेषां समीपं यदा गच्छति सः तदा वशीभवति इति विज्ञायते। तदनन्तरं दशां मन्त्राणां दशहोतृमन्त्रम् इति नाम कथं चातुर्होत्रीमन्त्रम् इति नाम कथं सम्पन्नम् इति चेत् तस्यापि एकवाख्यानं वर्तते। किमिति चेत् प्रजापतिः ब्रह्मात्मन् वदसृजत तदकामयत समात्मना बध्येति आत्मन्नात्मन्नित्यामन्त्रयत। ब्रह्मा आत्मन्वत् जीवनोपेतं दशहोत्तरमन्त्राधिष्ठातृदेवतानां शरीरम् असृजत। तदनन्तरं ते पुत्ररूपाः खलु पुत्राणां प्रीत्यतिशयः वर्तते अस्माकं च तथैव तस्य प्रजापतेः अपि अस्ति। सः तदनन्तरम् अहं पुत्रेण सह सम्पद्येय सङ्गतो भवेयम् इति मत्वा तदनन्तरं तस्य आत्मन् इति अवदत्। परोक्षप्रिया एव हि देवाः इति उक्तत्वात् तस्य नाम दशहोत्रा इति, किन्तु तत्तन्नाम आच्छाद्य अपरेण नाम्ना आहूतवान् आमन्त्रितवान्। तेन आमन्त्रिते सति ब्रह्मणे आमन्त्रिते सति सः आत्मन् इति दशवारामन्त्रणमेव सः भोः इति प्रत्युत्तरं दत्तवान्। तस्मात् तदा प्रभृति तस्य दशहोता इति नाम सम्पन्नं भवति। तथैव सप्तहोतृविषये षड्होतृविषये पञ्चहोतृविषये च तत्तत् रीत्या तया रीत्या सम्पन्नं भवति। तदनन्तरं यः कनिष्ठपुत्रः वर्तते सः 4 आमन्त्रणादेव सः भोः इति प्रत्युत्तरं दत्तवान्। तस्मात् तस्य चतुर्होत्रा इति नाम सम्पन्नं भवति। तस्मादेव लोके तेन प्रजापतिना तस्य पुत्रस्य वरः दत्तः। कीदृशः वरः इति चेत् मया पृष्टः सति चन् त्वं 4 आमन्त्रणेनैव त्वया प्रत्युत्तरं दत्तं। तस्मात् त्वन्नाम्नैव एतेषां दशहोत्रमन्त्राणां कथनं भविष्यति लोके जनैः इति उक्त्वा तस्य वरं दत्तवान्। तस्मात् तत्प्रभृति एतावत्पर्यन्तं चातुर्होत्रीमन्त्राः इति एतेषां मन्त्राणां व्यवहारः क्रियते। यः पितुः वाक्यम् आदरेण शृणोति सः पितुः अत्यन्तं हृदयवर्ती भवति। नेदिष्ठो हृद्यतमः नेदिष्ठो ब्रह्मणो भवति। तस्मात् शुश्रूषुः पुत्राणां हृद्यतमः नेदिष्ठो हृद्यतमः नेदिष्ठो ब्रह्मणो भवति। इत्युक्त्वात् नेदिष्ठः नाम अतिसमीपवर्ती इत्यर्थः। यः पितुः वाक्यम् आदरेण शृणोति स एव तस्य अतिसमीपवर्ती भवति। तदेव न, किन्तु हृद्यतमः अपि भवति, हृदयसमीपवर्ती इति भवति। तस्मात् एतद् ज्ञानं यस्य भवति तेषामपि ते अपि ब्रह्मणः समीपवर्तिनः भवन्ति इति विज्ञायते फलश्रुतिः। एतावत्पर्यन्तम् उक्तम्। अवकाशदत्तवभ्यः समस्तजनेभ्यः सादर नमस्कारं करोमि। ఇంతవరకు ఈరోజు సాయం సత్రం శాస్త్రార్థ గోష్ఠి సమాప్తమైంది. రేపు ఉదయం 9 గంటలకల్లా మళ్ళీ ప్రారంభం కాబోతుంది. ఇక్కడ ఆహార వ్యవస్థ అంతా కూడా మనం సంధ్యావనానంతరం మీరు 9 గంటలకు రావాలి. ఎందుకంటే రేపు ఒక పూట ఇప్పుడు ఇద్దరితో ఆప్ చేసాను 6 గంటలకు ఆపుదామని మనం అనుకున్నాం కదా.
ఆహార కొద్ది తీసుకురండి. మరి చాలా దూరం వెళ్ళాల్సి వస్తుంది. మరి ఉండండి, ఇక్కడ సౌకర్యం ఉంది. మీరు ఇంటికి పోతారా? సరే సరే సరే. ఆహారం తీసుకెళ్తే మంచి ఇష్టం. సరే సరే సరే. ఆయురాశాస్తే ప్రజాస్తమాశాస్తే ప్రజాతమస్యామాశాస్తే ఉత్తరాన్ దేవయజ్ఞామాశాస్తే భూయోపనిష్కరణమాశాస్తే దివ్యంధామాశాస్తే విశ్వం ప్రియమాశాస్తే యదనేన హవిషాశాస్తే తదస్యాత్ తదధ్యాత్ తదస్మై దేవాయంతాం తదగ్నిర్దేవో దేవేభ్యో వదతే వయమగ్నేర్మానుషాః ఇష్టం చ వీరం చ ఉభే చ నోద్యావా పృథివీ అగుంహసస్పాతాం ఇహయర్వామస్యేదం చ నమో దేవేభ్యః సర్వానువా ఏషో కామాన్ ప్రవేశయతి योऽग्निरं बाधाय व्रतमुपैति स यदनिष्वा प्रयायात् अकामप्रीता एनं कामानानुप्रयायुः अतेजा अवीर्यः स्यात् सजुहुयात् तुभ्यन्ताङ्गिरस्तमा विश्वाः सुक्षितयः पृथक् अग्ने कामायेन इति कामानेवास्मिन् दधाति कामप्रीता एनं कामा अनुप्रयान्ति तेजस्वी वीर्यावान् भवति। नमो विष्णवे बृहते करोमि। ओम शांति शांति शांति। आकीशाद्या सुमनसः सर्वार्थानां उपक्रमे अन्नत्वाकृतकृत्यास्य स्तन्नमामि गजाननं यस्य निःश्वसितं वेदायो वेदेभ्योऽखिलं जगत् धर्ममेतमहं वन्दे विद्यातीर्थमहेश्वरं। वेदार्थस्य प्रकाशेन तपोहार्दं निवारयन् समर्थांशुहृदयात् विद्यातीर्थमहेश्वरः अविद्याभानुसन्तप्तो विद्यारण्यमहं भजे यदर्ककरदत्तानामरण्यं प्रीतिकारणं। स्वकाय नमः। श्री उपलूरु गणपति शास्त्री वेदशास्त्र परिषद पंचविंशत्यधिकशत जयंती उत्सव वेदशास्त्र विद्वान् महासभा कार्यक्रमः अयं पूर्वदिने प्रक्रान्तः। अयं ज्ञानविद्यात्मक अध्यात्म विद्या विद्यानां वादप्रवदतामहम् इति गीताचार्याः वादः मत्स्वरूपः इत्यब्रुवन्। तत्त्वबुभुत्सु कथावादः तत्त्वनिर्णयः तत्रैव जायते। वादर्थं तदर्थमेव इयं सभा प्रवृत्ता। सत्रत्रयात्मकत्वेन अयं यज्ञः अत्र प्रवर्तते। तृतीयं सत्रमिदम् आरभ्यते। पूर्वदिने प्रातः मध्याह्ने च सत्रद्वयं समाप्तम्। अस्मिन् यज्ञे सर्वे यजमानाः सर्वे ऋत्विजः सत्रत्वात्। अतः प्रायशः यज्ञे 17 संख्याकाः 16 ऋत्विजः सदस्यः 17। तत्रापि 17 संख्याकाः एव सन्ति विद्वांसः। ऋग्वेदेन होता करोति यजुर्वेदेनाध्वर्यो सामवेदेन विज्ञाता सर्वैर्ब्रह्मा इत्येवं रूपेण चतुर्धा विभागोऽपि तत्र वेदविषये ऋत्विग्विषये च दृश्यते। अत्रापि तर्कशास्त्र वेदान्तशास्त्र मीमांसाशास्त्र व्याकरणशास्त्ररूपेण वेदभाष्यरूपेण च अत्रापि विभागाः एवमेव दृश्यन्ते। पूर्वदिने सर्वेष्वपि
शास्त्रेषु अविद्वन्मणिभिः शास्त्रार्थाः अनुगृहीताः अस्मिन् दिनेपि कार्यक्रमो भविता अस्याः सभायाः आध्यक्ष्यं निर्वोढुं वेदान्तशास्त्रे न्यायव्याकरणशास्त्रयोश्च शास्त्रान्तरेषु कृतभूतपरिश्रमाः ये श्रीपादसुब्रह्मण्यशास्त्रिमहाभागाः अस्माकं प्रार्थनाम् अङ्गीकृत्य दयया उपस्थिताः सन्ति अत्र विराजमानाः दृश्यन्ते। ते सम्प्रार्थ्यन्ते अस्मिन् तृतीयसत्रनिर्वहणाय सभामिमां सञ्चालयितुं ते सम्प्रार्थ्यन्ते मया। शास्त्री श्री उपलोर्गानन्दशास्त्री महोदयानाम् आशीर्बलात् अनुग्रहविशेषेण च ते अङ्गीकृत्य सभामिमां प्रचालयिष्यन्ति इति अहं विश्वसिमि। इतः परं तेषाम् अङ्गीकारं स्वीकृत्य पश्चात् कार्यक्रमं स्वरूपं निवेदयितुम् इच्छामि। तेषाम् अङ्गीकारं स्वीकृत्य इतः परम् अत्र उपस्थितानां विदुषां येषु शास्त्रेषु परिचयः अत्र निर्दिष्टकार्यक्रमानुसारेण तन्निर्वहणं ते करिष्यन्ति। तान् सविनयं पुनः एकवारं सम्प्रार्थये। मूर्तिजता सभाये नमः। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री उप्पुलूरि गणपति शास्त्री वेदशास्त्र परिषदः द्वितीयदिने तृतीयं सत्रम् इदानीम् आरभ्यते। इदं भाग्यमिति अहं विश्वसिमि। न केवलं मम सर्वेषां पण्डितानाम् अस्यां सभायां भागग्रहणमेव महाभाग्यमिति महद्भाग्यमिति च अहं भावयामि। तेषां महानुभावानाम् आशीर्वादः सकुटुम्बानाम् अस्माकं सर्वेषां फलप्रदः अवश्यं भवति। अस्मिन् सदसि महान्तः बहवः पण्डितवरेण्याः सन्ति। तथापि अस्य सदसः आध्यक्ष्यं निर्वोढुं मम अवकाशः महामहोपाध्यायैः पंडितरत्नैः अनेकशास्त्र विद्वद्भिः ब्रह्मश्री विष्णुभट्ट सुब्रह्मण्य दीक्षित घनपाठी महाशयैः मम दत्तः। तत्र केवलम् अस्माकं गुरूणां ब्रह्मीभूतानां गौड़ सुब्रह्मण्य शास्त्री महाशयानां अनुग्रह एव कारणं। यथा गुरोस्थाने शिष्यः याज्ञकुलानि गत्वा इति वर्तते, तथैव तेषामेव इदं स्थानम् इति मत्वा
अहं स्थानमिदं स्वीकृतवान् इति सविनयं विज्ञापयामि। तत्र अस्मिन् तृतीयसत्रे 7-8 वा पण्डिताः सन्ति वाक्यार्थं कर्तुं। समयः अत्यन्तम् अल्पः अस्ति इत्यपि भवन्तः सर्वे जानन्ति। 20 निमेषपर्यन्तं तत्र पण्डिताः स्वीयं वाक्यार्थं कर्तुं प्रभवन्ति। तत्र प्रथमतः वेदभाष्ये हरिसीताराममूर्ति घनपाठि महाशयैः तत्र वेदभाष्ये विद्यारण्यभाष्ये वाक्यार्थः क्रियते। कृपया ते वाक्यार्थं कुर्वन्तु इति प्रार्थ्यते मया। ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सभायै नमः। साध्यक्षायै दर्शपूर्णमासप्रकरणे होत्रा पठ्यमानाः सामवेदी मन्त्राः सन्ति। तेषु मध्ये द्वितीय तृतीय चतुर्थमन्त्रान् अधिकृत्य मया इदानीं किञ्चित् प्रस्तूयते। यद्यपि सामवेद्याख्याः ऋचः 11 सन्ति, तथापि द्वितीय तृतीय चतुर्थानां तिसॄणां ऋचां तृचत्वेन व्यवहृतत्वात् तृचविषयः मया अत्र स्वीकृतः। यद्यपि एतेषां मन्त्राणां दर्शपूर्णमास यागे होतरेः इति होतृनामक ऋत्विदाह्वानानन्तरं येषां मन्त्राणां विनियोगो दृश्यते। तत्र यदा होता सामवेदी मन्त्रोच्चारणं करोति तस्मिन् काले अध्वर्युः अग्नौ समिन्निक्षेपः करोति इत्येवं निक्षेपं करोति इत्येवं रूपेण तत्र विनियोगो दृश्यते। तृचमध्ये प्रथममन्त्रः एवं वर्तते। अग्न आयाहि वीतये गृणानो हव्यदातये निहोता सत्स्य बर्हिषि इति। तत्र मन्त्रार्थः एवमस्ति। हे अग्ने आयाहि अस्मिन् कर्मणि त्वम् आगच्छ इति होता अग्निम् आह्वयति। किमर्थम् अग्नेराह्वानम् इति चिन्तायां हव्यदातिः वीतिः इति प्रयोजनद्वयं दृश्यते। हव्यदातिर्नाम यजमानेन दीयमानं यद्हविः तत् देवेभ्यः दानं तस्मै दानार्थम् इति एकं प्रयोजनम्। अपरं तु वीतिः इति। वीतिर्नाम यजमानेन दीयमानस्य हविषः अग्निद्वारा देवानां भक्षणम् इति अपरं प्रयोजनम्। मन्त्रे द्वितीयपादे गृणानो हव्यदातये इत्यत्र गृणानः इति पदस्य वदन् इति भाष्यकारैः अर्थः व्याख्यातः। किं वदन् इति चेत् हे देवाः भूलोके यजमानः युष्मदर्थं भवेद्दास्यति, अतः तदर्थं भवद्भिरागत्य भविस्वीकृत्य भक्षणीयम् इति वदन् आयाहि इति अन्वयः। तदनन्तरम् उत्तरपादे निहोता सत्स्य बर्हिषि इत्यत्र निषत्सि इति क्रियापदस्य निषीद उपविश इत्यर्थः। अत्र आगत्य बर्हिषि यज्ञे होता देवानाम् आह्वाता भूत्वा उपविश इति प्रार्थना क्रियते। मन्त्रे मर्यादापूर्वक उपवेशप्रार्थना क्रियते। तथा च देवेभ्यः हविर्दानार्थं हविर्भक्षणार्थं च अत्र आगच्छ
आगत्य देवास्तादा भूत्वा अस्मिन् यज्ञे उपविश इति प्रथममन्त्रार्थः। अत्र कश्चन संशयः। भवता अग्निमाह्वयति देवानां भक्षणार्थं यजमानेन कर्तव्यम् इत्येवं रूपेण, परन्तु यजमानेन देवताभक्षणं कथं वा जायते? तस्मै दीयते अग्नौ प्रक्षिप्यते अग्निरेव भुङ्क्ते। देवताभक्षणार्थम् अत्र त्वमागच्छ, देवाः आगच्छन्तु। यद्यपि भवद्भ्यः यजमानेन हविषि दीयन्ते तद्भक्षणार्थं ये देवाः भवन्तः अत्र आगत्य स्वीकुर्वन्तु इति प्रार्थना यदि क्रियेत तर्हि समञ्जसं भविष्यति, परन्तु तथा नास्ति। आह्वानं तु कृतम् इत्येव प्रथमतया उक्तं। गुणानुशब्दपदात् देवतालोके गत्वा वा अथवा यथा कथञ्चित् देवान् आहूय अत्र आगच्छन्तु, अत्र यजमानः हविर्दास्यति, भवन्तः स्वीकुर्वन्तु इत्येवं रूपेण वदन् सन् त्वमत्र आगच्छ इति खलु। तर्हि दानं तु साक्षात् अग्नौ एव प्रक्षिप्यते यजमानेन, अग्निरेव भुङ्क्ते। देवानां भक्षणार्थमिति प्रयोजनम् अत्र कथं वा सङ्गच्छति इति कश्चन संशयः। अनन्तरं हव्यदानं, भक्षणं दानम् उभयमपि देवकर्तव्यं, परन्तु अत्र तु देवाः न सन्ति, देवानाम् आह्वानं नास्ति, कथं वा इदं सङ्गच्छति इति संशयस्य अवकाशः। समाधानं किञ्चित् वक्तुं यदि शक्येत। देवाः न प्रत्यक्षसिद्धाः न दृश्यन्ते अस्माभिः न दृश्यन्ते, परन्तु अग्निरेव दृश्यते इति कृत्वा, अपि च मन्त्रान्तरेपि हव्यं वहति इति मन्त्रान्तरे दृश्यते। हव्यन्नो वहेति सोः ब्रवीत् इति देवाः अग्निं प्रति पृष्टवन्तः इति। तदा अनन्तरम् अग्निः हव्यवाहनं कृतवान् इति हव्यवाहनो भविष्यति। अत एव अग्नौ अस्माभिः हवींषि प्रक्षिप्यन्ते। तदनन्तरम् अग्निद्वारा तत्समीपं प्रति गच्छन्ति। तथा तद्वारा परम्परया वीतये इत्यस्य भक्षणार्थं तत्र विशेषः वीतये शब्दविषयः वसति प्रत्ययविषयः। तस्मात् तिन् क्रियां तिन् स्यात् भावे, तथा च भक्षणं भविष्यति, तदर्थम् इत्यर्थलाभो भवति।